भूर्भुवत्सुवः तत्सर्वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ श्री गायत्र्यै नमः। ॐ जगन्मात्रे नमः। ॐ परब्रह्मस्वरूपिण्यै नमः। ॐ परमार्थप्रदायै नमः। ॐ जप्यायै नमः। ॐ ब्रह्मतेजोविवर्धिन्यै नमः। ॐ ब्रह्मास्त्ररूपिण्यै नमः। ॐ भव्यायै नमः। ॐ त्रिकालध्येयरूपिण्यै नमः। ॐ त्रिमूर्तिरूपायै नमः। ॐ सर्वज्ञायै नमः। ॐ वेदमात्रे नमः। ॐ मनोन्मन्यै नमः। ॐ बालिकायै नमः। ॐ तरुण्यै नमः। ॐ वृद्धायै नमः। ॐ सूर्यमण्डलवासिन्यै नमः। ॐ मन्देहदानवध्वंसकारिण्यै नमः। ॐ सर्वकारणायै नमः। ॐ हंसारूढायै नमः। ॐ वृषारूढायै नमः। ॐ गरुडारोहिण्यै नमः। ॐ शुभायै नमः। ॐ षट्कुक्षिण्यै नमः। ॐ त्रिपदाय नमः। ॐ शुद्धायै नमः। ॐ पञ्चशीर्षायै नमः। ॐ त्रिलोचनायै नमः। ॐ त्रिवेदरूपायै नमः। ॐ त्रिविधायै नमः। ॐ त्रिवर्गफलप्रदायिन्यै नमः। ॐ दशहस्तायै नमः। ॐ चन्द्रवर्णायै नमः। ॐ विश्वामित्रवरप्रदायै नमः। ॐ दशायुधधरायै नमः। ॐ नित्यायै नमः। ॐ सन्तुष्टायै नमः। ॐ ब्रह्मपूजितायै नमः। ॐ आदिशक्त्यै नमः। ॐ महाविद्यायै नमः। ॐ सुषुम्नाभायै नमः। ॐ सर्वस्वत्यै नमः। ॐ चतुर्विंशत्यक्षराढ्यायै नमः। ॐ सावित्र्यै नमः। ॐ सत्यवत्सलायै नमः। ॐ सन्ध्यायै नमः। ॐ रात्र्यै नमः। ॐ सन्ध्यारात्रिप्रभाताख्यायै नमः। ॐ साङ्ख्यायनुकूलोद्भवायै नमः। ॐ सर्वेश्वर्यै नमः। ॐ सर्वविद्यायै नमः। ॐ सर्वमन्त्राद्यै नमः। ॐ अव्यायै नमः। ॐ शुद्धवस्त्रायै नमः। ॐ शुद्धविद्यायै नमः। ॐ शुक्लमाल्यानुलेपनायै नमः। ॐ सुरसिन्धुसमायै नमः। ॐ सुरसिन्धुसमायै नमः। ॐ सौम्यायै नमः। ॐ ब्रह्मलोकनिवासिन्यै नमः। ॐ प्रणवप्रतिपाद्यार्धायै नमः। ॐ प्रणतोद्धरणक्षमायै नमः। ॐ जलाञ्जलिसुसन्तुष्टायै नमः। ॐ जलगर्भायै नमः। ॐ जलप्रियायै नमः। ॐ स्वाहायै नमः। ॐ स्वधायै नमः। ॐ सुधासंस्थायै नमः। ॐ स्रौषड्वौषट्-षट्क्रियायै नमः। ॐ सुरभ्यै नमः। ॐ षोडशकलायै नमः। ॐ मुनिबृन्दनिषेवितायै नमः। ॐ यज्ञप्रियायै नमः। ॐ यज्ञमूर्त्यै नमः। ॐ सृक्सृवाज्यस्वरूपिण्यै नमः। ॐ अक्षमालाधरायै नमः। ॐ अक्षमालासंस्थायै नमः। ॐ अक्षराकृत्यै नमः। ॐ मधुच्छन्दऋषिप्रीतायै नमः। ॐ स्वच्छन्दायै नमः। ॐ छन्दसान्निध्यै नमः। ॐ अङ्गुलीपर्वसंस्थानायै नमः। ॐ चतुर्विंशतिमुद्रिकायै नमः। ॐ ब्रह्ममूर्त्यै नमः। ॐ रुद्रशिखायै नमः। ॐ सहस्रपरमायै नमः। ॐ अम्बिकायै नमः। ॐ विष्णुहृदयायै नमः। ॐ अग्निमुख्यै नमः। ॐ शतमध्यायै नमः। ॐ शतवरायै नमः। ॐ सहस्रदलपद्मस्थायै नमः। ॐ हंसरूपायै नमः। ॐ निरञ्जनायै नमः। ॐ चराचरस्थायै नमः। ॐ चतुरायै नमः। ॐ सूर्यकोटिसमप्रभायै नमः। ॐ पञ्चवर्णमुख्यै नमः। ॐ दात्र्यै नमः। ॐ चन्द्रकोटिशुचिस्मितायै नमः। ॐ महामायायै नमः। ॐ विचित्राङ्ग्यै नमः। ॐ मायाबीजनिवासिन्यै नमः। ॐ सर्वयन्त्रात्मिकायै नमः। ॐ सर्वतन्त्रस्वरूपायै नमः। ॐ जगद्दितायै नमः। ॐ मर्यादापालिकायै नमः। ॐ मन्यायै नमः। ॐ महामन्त्रफलप्रदायै नमः। इति श्री गायत्री अष्टोत्तरशतनामावली समाप्तः।